ஸ்ரீ அத்தியாயம் புருஷோத்தம யோகம் ஸ்ரீமதீதை பதனங்கம் அதா புருஷோத்தமயம் ஸ்ரீபகவன் வாச்ச ஊத்தமூலமதாத் எய்ம் சந்தாசி எஸ் பண்ணி எம் வேத சேதவித் அதட்சோத் தம் பிரனப்பவா விஷயப்பதட்ச மூளியனு

तमेव सात्यं पुरुषं प्रबज्ञे यदत्प्रवृद्धे प्रसृता पुराणी निर्माणमोवाजिदसङ्खदोषा अध्यात्मनित्या विनिवृद्धकामाद द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञये कथिन्त्यमूढात्पदमव्ययं तत् न तत्पासयति सूर्यो न च शाङ्को न भावकः यत् गत्वा न निवर्तन्ति तत्थाम मा परमं मम ममैवां चो जीवलोके जीवबोधसनादनः मनःषष्ठानेन्द्रियाणि प्रकृतिस्थानि कर्ष्यति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामधीश्वरः गृहीत्वैतानि संज्ञादि वायुर्गन्धानि वाचयात् श्रोत्रं सच्चुक्स्पर्शनञ्च रसनं घ्राणमेव च अधिष्ठायमनच्छायं विषया न उपसेवते उत्क्रामन्तं स्थितं वा वा विपुज्ञानं वागुणान्वितं विमूढानानुभक्ष्यन्ती पक्ष्यन्ति ज्ञानसच्युषः यदन्तो योगिनच्छैनं पच्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मनो नैनं पच्य यसितसः यदादित्यकदं तेजो जगत्पासयते किलं यच्चमसि यच्चाग्नौ तत्तेजो वित्ति मामकं कामाविच्छज भूतानि तारयां यह मोजसा पुष्णामि सौषधीक् सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्न दुः सर्वस्य सागं कृतिसन्निविष्टो मत्तस्मृतिर्ज्ञानमबोहनञ्च वेदै च सर्वैरगमेव वेद्यो वेदान्तकृत्वेद विदेव चागं स्वामिवौ वाव। पुरुषौ लोके सरक्षा शर एव च सर्वाणि भूतानि उच्य उत्तमपुरुषस्वन्यपरमात्मेत्युदाकृतः योगोलत्रयमाविच्य पिबत्यौ व्यय ईश्वरः यस्माक्षरमधितोहमक्षरात् अपि सोत्तमः अधोस्मि लोगे वेदे च प्रदिदक् पुरुषोत्तमः व्यो मामेवमसंहूढो पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत ಇ ಗುಹ್ಯತಮ ಶಾಸ್ತ್ರ ಮಯಾನಕ ಎ ಬುದ್ಧಿಮಂಸ್ಯಾತ್ಕೃತೃದ ಯ ಭಾರತ ಇ ಶ್ರೀಮದ್ಭಗವದ್ಗೀತೂಪನಿಷ್ಯತ್ ಸುಬ್ರಹ್ಮವಿ ಯೋಗ ಶಸ್ತ್ರೀ ಶ್ರೀಕೃಷ್ಣಾರ್ಜುನ ಸಂವಾ ಪುರುಷೋತ್ತಮ ಯೋಗೋ ನಮ್ಮ ಪಂಚದಶ್ಯಾ